बुद्धेर्भेदं धृतेश्चैव गुणतस्त्रिविधं शृणु। प्रोच्यमानमशेषेण पृथक्त्वेन धनञ्जय। बुद्धेः भेदं धृतेः च एव गुणतः त्रिविधं शृणु। प्रोच्यमानम् अशेषेण पृथक्त्वेन धनञ्जय। बुद्धेर्भेदं धृतेश्चैव गुणतस्त्रिविधं शृणु। प्रोच्यमानमशेषेण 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 पृथक्त्वेन धनञ्जय।